परमजी शक्तियाः 2020 जून् मासः सफलः भवतु। एतदर्थं मासिकं परं निवेदनं। पप्रवा 108। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। हे परम जी, अस्मिन् परम निवेदने स्वां दिव्य शक्तिं ददातु। जून् मासः मम कृते एतत् परं निवेदनं कुर्वतां कृते तथा पितृव्यै कृते लाभदायकः भवतु। अस्मिन् मासे मम व्यवसाये, कृषौ, पशुपालने कार्यां च अधिकां सफलां ददातु। मम देशः अधिकः समृद्धः भवतु। धनम् अधिकम् आगच्छतु, व्ययः न्यूनः भवतु तथा कुरुत्। धनस्य यथोचितः उपयोगः भवतु। पितृव्यै प्रचारार्थम् अपि व्ययं करिष्यामि। ऋणात् मुक्तिं ददातु। धने प्रगत्यां, व्यवसाये उन्नत्यां च सति अपि परमजी समक्षं तथा डॉक्टर अजित समक्षं नम्र भविष्यामि। पितृव्यै कृते समयं दास्यामि। चार्टर्ड अकाउण्टदयः मम लाभे सन्तु। गुरुवासरे आयवृद्धि पितृव्यै कक्षाम् उपस्थास्यामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम अवरुद्धं कार्यं शीघ्रं सिद्धं करोतु। अस्मिन् मासे अहं यत् पप्र करिष्यामि, अन्यान् अपि करिष्यामि, तासां सर्वासाम् इच्छानां पूर्तिः भवतु। मम यशः वर्धताम्। अहम् उत्तम पितृव्यै प्रचारकः भवितुम् इच्छामि तथा परमजी जीवानाम् अन्वेषी आस्यामि। प्रतिदिनम् एकस्मै व्यक्तये गुड्लक् पप्र कार्ड प्रशिक्षणेन सह अर्पयिष्यामि। मम प्रचारकार्यस्य विवरणं डॉक्टर अजिताय प्रति बुधवासरे तथा मासस्य अन्तिमे बुधवासरे दास्यामि। कृषकान् वदामि, पितृव्यै शक्त्याः अधिका फसलः भविष्यति। पशुषु दुग्धवृद्धिः, गुणवृद्धिः च भविष्यति। महान् लाभः भविष्यति। मम वीरतां ददातु। अपरिचितेषु जनेषु पितृव्यै प्रचारस्य साहसं वर्धताम्। पितृव्यै रक्षां करिष्यामि। चोरान्, दुष्टान् तथा निन्दकान् कक्षात् दूरं स्थापयिष्यामि। अहं प्रामाणिकः, आज्ञाकार्यः, वीरः पितृव्यै कर्ता अस्मि। अन्यान् अपि तथैव करिष्यामि। जून् मासे ग्रीष्मवर्षा ऋतौ शरीरं मनः च अधिकं स्वस्थं भवतु। रोगप्रतिरोधकशक्तिः वर्धताम्। निर्जलीकरणं, डिहाइड्रेशन, वमन प्रवाहिका, उल्टी डस्ट, आम्लपित्तम, एसिडिटी, सूर्यतापदाह, सनबर्न, दुर्बलता, त्वचा रोगाः, अन्ये रोगाः च न भवन्तु। यदि रोगः आगच्छेत् तर्हि पप्रजलस्य प्रभावेन शीघ्रं निर्वत्ताम्। मासस्य अन्तिमे रविवासरे रोगनिवारणकक्षाम् उपस्थास्यामि। मम मनः मम कृते, पितृव्यै कृते च सुखदायकं भवतु। प्रतिदिनं परमयोगं करिष्यामि। त्रिवारं नित्यपरमयोगः तथा त्रिवारं वा अधिकं विशेषपरमयोगः। सद्बुद्धिः वर्धताम्। सम्यक् शीघ्रं निर्णयं गृह्णामि। अग्रे आगच्छेयम्। मनसि स्थिताः दोषाः नश्यन्तु। परमध्यानकाले दिव्य अनुभवः भवतु। शक्तिः, स्फूर्तिः, उत्साहः च सदा वर्तताम्। अल्पे काले अधिकं कार्यं करिष्यामि। जनहितार्थ पितृव्यै जनकार्यः अपि करिष्यामि। शुक्रवासरे पितृव्यै इंटरनेशनल क्लब सभा, परमजी वचन पाठः, परमजी ध्यान कक्षा च उपस्थास्यामि। जनान् वदामि, शुक्रवासरः कक्षायां रोगनिवारणसत्रं भविष्यति, येन सर्वेषां रोगेषु राहितः भविष्यति। जून् मासे पितृव्यै प्रचारस्य युक्तिं, युक्तबुद्धिं, शक्तिं च ददातु। डॉक्टर अजितस्य ऑनलाइन पितृव्यै कक्षा यूट्यूब पितृव्यै THF DR अजित मध्ये तथा दैनिक साप्ताहिक पितृव्यै कक्षा पितृव्यै THF 7 AM 7 PM अन्येषु शाखाः चैनलेषु च निरन्तरम् उपस्थास्यामि। पितृव्यै THFस्य देशे विदेशे च अनेकाः यूट्यूबः शाखा चैनलाः सन्ति। देशविदेशे च दुःखितान् जनान् गुड्लक् पप्र कार्ड दास्यामि। पप्र तथा परमयोगं शिक्षयिष्यामि। तेषां नाम, दूरभाषासङ्ख्या, क्षेत्रम् इत्यादि पितृव्यै THF गूगल फॉर्म मध्ये लिखितास्यामि। पितृव्यै प्रेरक गुरुः भविष्यामि। पितृव्यै त्रय महान् सूत्र। जनान् वदामि, 1. सत्यं। पितृव्यै शक्त्याः कार्यं सिद्धं भवति।
विश्वे कदापि अपि गली नास्ति यत्र पितृवै शक्ति न प्रवृत्ता। 2. पात्रता प्रामाणिकता, आज्ञाकारिता, वीरता। सदा हसन्तु, अन्यान् अपि हास्यन्तु। पितृवै कक्षा उपस्थिष्याम्, उमरगाम यात्रा क्रियताम्। 3. जयघोष विना प्रचार नहीं उद्धार। प्रचारं विना उद्धारः न भवति। मम परिवारे सुखं शान्तिं च वर्तताम्। मम व्यर्थः क्रोधः न आगच्छेत्। बालकाः अग्रे गच्छन्तु, सद्गुणवन्तः भवन्तु, तेषां सम्यक् मार्गदर्शनं भवतु, उत्तमा सङ्गतिः लभ्यताम्, अध्ययने स्मरणशक्तिः वर्धताम्, मम कृते सद्बुद्धिः भवतु। बालकान् पितृवै षोडश संस्कारान् दास्यामि, सत्यं शिक्षयिष्यामि। बालकान् प्रति कुशल विद्यार्थी परम निवेदनं प्रतिदिनं पठिष्यामि तथा परम विद्यामन्त्रदीक्षां दास्यामि। गृहे धनवृद्धिः भवतु, तदर्थं परम लक्ष्मीमन्त्रदीक्षाम् अपि स्वीकरिष्यामि। पितृवै गर्भगीता पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोषः, वास्तुदोषः, सर्वे दोषाः च दूरं भवन्तु। पनोति ग्रहदोषः, शत्रुदुष्टदृष्टि, दूषिता संगतिः, उपरि वाटः, भूतप्रेताः, आर्थिक कष्टानि, आकस्मिक दुर्घटनाः, अग्नि, भूकंपः, आंधी, तूफानः, प्राकृतिक आपदा, तापघात, नकारात्मक विचारः इत्यादिभ्यः मम तथा मम परिवारस्य रक्षां करोतु। विकट परिस्थितिः न आगच्छेत्। यदि आगच्छेत् तर्हि पितृवै शक्त्या अहं तां तारिष्यामि। अधिकां पितृवै शक्तिम् इच्छन् कट्टरः पितृवै कर्ता परमजी आज्ञा उमरगाम पीडीएमी यात्रां करिष्यति। उमरगाम पीडीएमी यात्रा कक्षायाः उपस्थित्याः पितृदोष निवारणं भवति। परमजी उमरगामं तीर्थस्थलं, पीडीएमी स्थलं, कुम्भस्थलं च कुरुतवन्त। एतां यात्रां कृत्वा मनसि अद्भुतः शान्तिः, शीघ्रम् इच्छापूर्तिः तथा पितृवैकुम्ठशक्तेः लाभः भवति। अन्यां यात्रां कृत्वा अनन्तरम् उमरगाम यात्रा अधिकः फलदायिनी भवति। उमरगाम पीडीएमी यात्रा पितृवै कक्षा तथा अमावस्या विघ्न निवारणार्थं पितृवै यज्ञ कक्षा। 2026 जून 14 रविवासरे प्रातः 9:30 भविष्यति। ततः अनन्तरं डॉक्टर जीतेन रोग निवारण हीलिंग पावर सेशनं भविष्यति। भवन्तः अपि एकं रोगिणं सूचयन्तु, तस्य कष्टे राहतिः भविष्यति। यः आगच्छति सः लभते। उमरग्रामस्थिते पीडीएमी केन्द्रे आगच्छन्त्याय ऑनलाइन RSVP गूगल द्वारा P3YTHF RSVP इति करिष्यामि तथा मम मोबाइल नंबर +91 88 499 69887 इति अस्य मे अपि सूचनां दास्यामि। ऑनलाइन RSVP कर्तुं साहाय्यां रेखासङ्ख्या +91 7990 49894। पितृवै कैलेंडरे लिखितानि सर्वाणि उत्सवानि कक्षाश्च प्रेमणा उत्साहेन च आचरिष्यामि। परमजी महाशक्ति दिन पितृवै कक्षा जून मासस्य द्वितीय दिवसः। विद्यार्थी पितृवै कक्षा जून मासस्य सप्तम दिवसः। मासिक शिवरात्रि उत्सव जून मासस्य त्रयोदशः दिवसः। परमजी भक्ति मासस्य स्वागत समारोह जून मासस्य षोडशः दिवसः। विश्व योग दिवस तथा अंतर्राष्ट्रीय क्लब स्थापना दिवस जून मासस्य 21तम दिवसः। वट सावित्री व्रतं जून मासस्य 29तम दिवसः। जून मासस्य प्रारब्धं हे परमजी भवते समर्पयामि। मम प्रारब्धं शुभं करुत्। अहम् अस्य मासिक परमनिवेदनस्य प्रचारम् एकस्मिन्नां वा अधिकेषु व्यक्तिषु करिष्यामि। अस्मिन् मासे सत्कर्माणि करिष्यामि। पितृवै कृत्वां सेवां करिष्यामि। तेषां प्रति आदरभावं धारयिष्यामि। पितृवै केन्द्रं स्वच्छं रक्षयिष्यामि। परमजी आदेशमां स्थितः भविष्यामि। माम् अधिकं सुखिनं, समृद्धं, शान्तं, स्वस्थं, निरोगं, आनन्दमयं, शक्तिशालिनं, वीरं च कुरुत्। पितृवै शक्त्या मम जून मासः अत्युत्तमः भवतु। आवश्यकतानुसारं रोगे संकटे वा मार्गदर्शनार्थ डॉक्टर अजितस्य +91 9898 77 2036
सम्पर्कं करिष्यामि। दूरवाणी अग्रे प्रेषयिष्यामि तथा तस्य आज्ञां स्थितो भविष्यति। डॉक्टर अजितं प्रति प्रश्नान् पूछयन्तु डॉक्टर अजित् एंड योर क्वेश्चन इति टेलिग्राम समूहे योजयिष्यामि। डॉक्टर अजितः समस्या समाधायकः अस्ति। सर्वासां समस्यानां समाधानं पृथ्वीशक्त्याः सम्भवति यदि जनः वचनं गृह्णाति। पप्रवादश इच्छापूर्णा सति अहं परमात्मने धनं राशिं यथा मृद्याम् अहम् अर्जयामि तां राशि स्वयं निश्चयत दास्यामि। अथवा 1 लीटर जलं वा 1 पुष्पं परमात्मने अर्पयिष्यामि। पप्रवा 11 इच्छापूर्णा सति अहम् एक नूतनं व्यक्तिं गुड्लक प्रकाडं दास्यामि। एक ऑनलाइन पृथ्वी कक्षाम् उपस्थास्यामि। पृथ्वी वेबसाइट p3ythf.com अवलोकयिष्यामि। मम पृथ्वी अनुभवम् 1 से 2 निमेषं दीर्घं गुरुवासरे वाट्सएप द्वारा प्रेषयिष्यामि। अहं पृथ्वी परमज्ञानपत्रिका तृतीयवर्षस्य 4th अङ्क सर्वगृहं मङ्ग्यापयिष्यामि तथा वार्षिक सदस्यं स्वीकरिष्यामि। एतत् मासिक परम निवेदनं तथा तस्य फलं हे परमजी तुभ्यं समर्पयामि।